अथ नवमोऽध्यायः श्रीनारायण उवाच अथाथ श्रूयतां चित्रं देवीमाहात्म्यमुत्तमम् अङ्गपुत्रेण मणुना यथाप्तं राज्यमुत्तमम् अङ्गस्य राज्ञपुत्रो भोच्चाक्षुषो मनोरुत्तमः पोलहम् नाम ब्रह्मा ब्रह्मर्षिं शरणं गतः ब्रह्मर्षे द्वामहम् प्राप्तः शरणं प्रणतार्तिहन् शाधि मां किङ्करम् स्वामिन् येनाहं प्राप्नुयां श्रियम् मेधिन्याश्चाधिपत्यं मे स्याद्यथावदखण्डितम् अव्याहतं भुजबलं शस्त्रास्त्रनिपोणं क्षमं सन्ततेश्चिरकालीनाप्यखण्डं वय उत्तमम् अन्ते पवर्गलाभश्च स्यात्तथोपदेशाद्यमे इत्येवं वचनं तस्य मनोकर्णपथे भवत् प्रत्युवाच मुनिः श्रीमान् देव्या स्राधनं परम् राजन्नाकर्णयवचो मम श्रोत्रसुखं महत् शिवामाराधयाद्यत्वं तत्प्रसादादिदं भवेत् चक्षुषवाच के दुर्गाराधनम् देव्यास्तस्या परमपावनम् केनाकारेण कर्तव्यम् मुनिरुवाच राजन्नाकर्ण्यतां देव्याः भोजनं परमव्ययं वाग्भवं बीजमव्यक्तं सञ्जयाप्यमनिशं तथा त्रिकालं सञ्जपन्मर्त्यो भुक्तिमुक्तिलभेतु हि न बीजं वाग्भवादन्यदस्तिराजन्यनन्दनजपासिद्धिकरं वीर्यबलवृद्धिकरं परम् एतस्य जापात्पाद्मोऽपि सृष्टिकर्ता महाबलः विष्णुर्यजपतः पालकपरिकीर्तितः महेश्वरोऽपि संहर्ता यजपादभवन्नृप लोकपालास्तथान्येऽपि निग्रहानुग्रहक्षमाः यदाश्रयादभूवंस्ते भलवीर्यमधोद्धताः एवं त्वमापि राजन्य माहेशीं जगदम्बिकां समाराध्य महर्द्धिं च लप्स्यसे चिरकालतः एवं स मोणिवर्येण पुलहेन प्रबोधितः अङ्गपुत्रस्तपस्तप्त त्वं जगामविरजां नदीं स च ते पे तपस्तीव्रं वाग्भवस्य जपेरतः रतः बीजस्य पृथिवीपालः शीर्णपर्णाशनो विभुः प्रथमेऽब्दे पल्लवाशो द्वितीये तोयभक्षणः त्रतेये देपवनभु तस्थो स्थाणुरीवा चलह एवम द्वादश वर्षाणि त्यक्ताहारस्य भूभुजह वाग्भवम जपतो नित्यं मते भानविता तथा च देव्या मन्त्रं सञ्जपथोरहः प्रादुर्दुरासी जगन्माता साक्षाच्छ्री परमेश्वरी तेजोमयी दुरादर्शा सर्वदेवमयीश्वरी उवाचाङ्गतनुजं तं प्रसन्नालितक्षरम् देवीवाच पृथिवीपालते यत्स्यािन्ति परमम्बरं तद्ब्रूहि सम्प्रदास्यामि तपसा ते सुतोषिता चक्षुष उवाच जानासि देवदेवेशि यत्प्रार्थ्यं मनसेप्सितं अन्तर्यामिस्वरूपेण तत्सर्वं देवपूजिते तथापि मम भाग्येन जातं यत्त्वदर्शनं ब्रवीमि देवि मे देहि राज्यं मन्वन्तराश्रितम् देवी उवाच दत्तं मन्वन्तरस्यास्य राज्यं महाबलास्ते च भविष्यन्ते गुणाधिकाः राज्यं निष्कण्टकं भावि मोक्षोन्ते चापि निश्चितः एवं दत्त्वा परं देवी मनवे वरमुत्तमम् जगामादर्शनं सद्यस्तेन भक्त्या च संस्तुता सोऽपि राजा मनुष्यष्टः प्रसादात्तु तदाश्रयात् बभुवमनोमान्योऽसौ सार्वभौमसुखैर्वृतः पुत्रास्तस्य बलोद्युक्ताः कार्यभारसहादृताः देवी भक्ताश्च शूराश्च महाबलपराक्रमाः अन्यत्र हाराज्यसुखास्पदाः एवं च चक्षुषमनोर्देव्याराधनथप्रभुः बभूवमनोवर्योऽसौ जगामान्ते शिवापदम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां दशमस्कन्धे देवी चरित्रे चक्षुषमनोवृत्तवर्णनं नाम नवमोऽध्यायः